त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखै बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्रेषु तटाके वनगोपयो यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु सहस्र अश्वमेधशतानि च कोटिगण्यप्रदानेन एकबिल्वं शिवार्पणम् एकञ्च बिल्ववृक्षस्य कोटियज्ञफलं भवेत् महादेवस्य पूज्यर्थम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं त्वया प्रयागे दृष्ट्या एकबिल्वं शिवार्पणम् उमाय सह देवेन वाहनं नन्दिशङ्करं मुच्यते सर्वभावेभ्यो एकबिल्वं शिवार्पणं तुलसी बिल्वनिर्कुण्डी अपमार्गपितखौ शमीचामलं दूर्वा अष्टबिल्वं प्रकीर्तिता बिल्वाष्टकमिदं पुण्यं यप्पडयः शिवसन्निधौ शिवलोकममाप्नोति शिवेन सह मोदते।